वन्दे मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे श्रीलक्ष्मीवल्लभारम्भां विघ्नोमनिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् ॐ भूः ॐ भवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो जनः प्रचोदयात् ॐ आपो ज्योतिरसोऽमृतं ब्रह्मभूर्भुवस्वरो शुभाभ्यां शुभे शोभनाभ्युदये मुहूर्ते श्रीमहाविष्णुराज्ञा प्रवर्तमानस्याद्य ब्रह्मणः द्विपरार्धेश्वरवराहकल्पे वैवस्वरमन्वन्तरे कलिके प्रथमपादे जम्बूद्वीपे भारतवर्षे भूतखण्डे दक्षिणदिग्भागे श्रीवेङ्कटाचलस्य श्रीहोबिलगरुडाचलस्य पूर्वदिग्भागे श्रीरङ्गास्योत्तरदेशे कृष्णाकावेर्योर्मध्यदेशे भगवदालये भगवद्भागवताचार्यचरणसन्निधौ वस्तुनिवर्तमानेन व्यावहारिकचन्द्रमाणेन प्रभवादि षट्संवत्सराणां मध्ये स्वस्ति श्री विश्वावसनाम संवत्सरे दक्षिणाजने हिमवन्तर्तो मार्गशीर्षमासे कृष्णपक्षे षष्ठ्यां वासरः वासरस्तु सौम्यवासरयुक्तायां शुभनक्षत्र शुभयोग शुभकर्णे मंगलविशेषण विशिष्टायां स्यां शुभतिथोऽस्य देवदेवस्य भगवतो नारायणस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीपुरुषोत्तमस्य एतदौ श्रीगिरिक्षेत्रवासिनः श्रीभुनीलासमेर श्री श्रीनिवासस्वामिनः प्रीत्यर्थो श्रीमान् हिरमानस्यात्रे सुगोत्रोद्भवस्य झान्सीराणी नाम्न्याः सहकुटुम्बस्यात्रे सुगोत्रोद्भवस्य वेङ्कटशीलादेवी नाम्न्याः सहकुटुम्बस्यात्रे सुगोत्रोद्भवस्य लक्ष्मीकुमारी नाम्न्याः सहकुटुम्बस्य गौतमसगोत्रोद्भवस्य वेङ्कटरामकृष्णाराव नामधेयस्य धर्मपत्नी इन्दिरादेवी नाम्न्याः सहकुटुम्बस्य त्रेसगोत्रोद्भवस्य वेङ्कटेश्वरराव नामधेयस्य सहकुटुम्बस्य त्रेसगोत्रोद्भवस्य श्रीनिवासचरणराजीव नामधेयस्य धर्मपत्नी श्रीलता नाम्न्याः सहकुटुम्बस्य त्रेसगोत्रोद्भवस्य जयशङ्करशर्मा नामधेयस्य धर्मपत्नी कमलादेवी नाम्न्याः सहकुटुम्बस्य त्रेसगोत्रोद्भवस्य हरिकुमार शर्माधेयस्य धर्मपत्नी मधुशारिणी नाम्न्याः सहकुटुम्बस्य त्रेसगोत्रोद्भवस्य राजलक्ष्मी नाम्न्याः सहकुटुम्बस्य त्रेसगोत्रोद्भवस्य कुमारात्रेयनामधेयस्य धर्मपत्नी सुपहिमबिन्दो नाम्न्याः सहकुटुम्बस्य पराशरगोत्रोद्भवस्य कृष्णकिशोरनामधेयस्य धर्मपत्नी रम्यप्रणीता नाम्न्याः सहकुटुम्बस्य भारद्वाजसुगोत्रोद्भवस्य श्रीकरनामधेयस्य धर्मपत्नी मानसा नाम्न्याः सहकुटुम्बस्य भारद्वाजसुगोत्रोद्भवस्य श्रीरामनामधेयस्य धर्मपत्नी अनुराधा नाम्न्याः सहकुटुम्बस्य काश्यपसगोत्रोद्भवस्य माजालक्ष्मी नाम्न्याः सहकुटुम्बस्य काश्यपसगोत्रोद्भवस्य शिवप्रसादनामधेयस्य धर्मपत्नी श्रीवल्ली नाम्न्याः सहकुटुम्बस्य यवालगोत्रोद्भवस्य वेङ्कटरमेशनामधेयस्य धर्मपत्नी श्रीदेवी नाम्न्याः सहकुटुम्बस्य वसिष्ठगोत्रोद्भवस्य शरच्चन्द्रनामधेयस्य धर्मपत्नी निहिता नाम्न्याः सहकुटुम्बस्य वल्लट्टगोत्रोद्भवस्य चन्द्रशेखरनामधेयस्य धर्मपत्नी सुब्रह्मण्येश्वरी नाम्न्याः सहकुटुम्बस्य कुलकलगोत्रोद्भवस्य पट्टाभिनामधेयस्य धर्मपत्नी पद्मा नाम्न्याः सहकुटुम्बस्य विष्णुगोत्रोद्भवस्य अरुणप्रकाशनामधेयस्य धर्मपत्नी सुनीता नाम्न्याः सहकुटुम्बस्य पुष्पालगोत्रोद्भवस्य आदिशिववरप्रसादनामधेयस्य धर्मपत्नी सत्यवाणी नाम्न्याः सहकुटुम्बस्य नवडन्दलगोत्रोद्भवस्य अंजनाप्रिया नाम्न्याः सहकुटुम्बस्य विष्णुगोत्रोद्भवस्य ललितम्मा नाम्न्याः सहकुटुम्बस्य पुष्पनीलगोत्रोद्भवस्य बालकुण्डय्यनामधेयस्य धर्मपत्नी अंजम्मा नाम्न्याः सहकुटुम्बस्य पवडिपल्लगोत्रोद्भवस्य निरञ्जनकुमार नामधेयस्य धर्मपत्नी वेङ्कटदुर्गा नाम्न्याः सहकुटुम्बस्य पुनगशरगोत्रोद्भवस्य उषाराणी नाम्न्याः सहकुटुम्बस्य सिरिशैलगोत्रोद्भवस्य शारदा नाम्न्याः सहकुटुम्बस्य सबान्धवस्य परिवारस्य क्षेमस्थैर्गृहनिवेद्यविजयाभयायुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं मेतरो श्रीगिरिक्षेत्रवासिनः श्रीभुनीलासमेर श्री श्रीनिवासस्वामिनः ऋतुपादारण्ये गोक्षेत्रे गोपूजां करिष्ये।